वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। मित्राणि, शुद्धिकौमुदी वर्गे अद्य अस्ति त्रयोविंशतितमी कक्षा। पूर्वतनकक्षायां वयं फाल्गुणमासे महाशिवरात्रिपर्व भवति इति वाक्यस्य चिन्तनं कृतवन्तः। फाल्गुणमासः इति न वक्तव्यं, फाल्गुणमासः इति वक्तव्यम् इति ज्ञातवन्तः। अद्य ततः अग्रिमं भागं परिशीलयामः। शुद्धिकौमुदी पुस्तके 85तमं पृष्ठम् अधोभागे अस्ति अग्रिमं वाक्यं। निस्थानम् इति शब्दस्य विषये विवेचनं क्रियते। निस्थानात् यानम् इदानीं निर्गतम्। निस्थानात् यानम् इदानीं निर्गतम्। निस्थानात् इति प्रयोगः न दोषाय। कश्चन प्रश्नः भवति। सामान्याः अभ्यासिनः ये स्मः वयम्, अस्माकं मनसि अत्र पूर्वपक्षः कः इत्येव कदाचित् न ज्ञायेत। न भवेत् इति किमर्थं वदति इति प्रश्नः भवितुमर्हति। तदर्थं किञ्चित् स्पष्टीकरणं करोमि। पूर्वं परिस्थितिः इति कश्चन शब्दः आगतः आसीत्। तस्मिन् शब्देपि एवं विप्रतिपत्तिः दर्शिता आसीत्। किमिति चेत् तत्र परि इति उपसर्गः अस्ति, अनन्तरं स्थितिः इत्यत्र ष्ठा स्था धातुः अस्ति। एकं सूत्रमस्ति, तद् सूत्रं वदति उपसर्गात् सुनोति सुवति स्यति इत्यादि दीर्घं किञ्चन सूत्रमस्ति। तद् सूत्रं वदति उपसर्गात् अनन्तरम् उत्तरत्र यदि एते धातवः भवन्ति, सुनोति सुवति स्यति स्तौति स्तोभति स्था सेनया सेधि सिच सज्ज संज इत्येते धातवः भवन्ति चेत् उपसर्गात् अनन्तरं तत्र यः सकारः अस्ति तस्य सकारस्य षकारः मूर्धन्यषकारः भवति इति सूत्रं वदति। तस्मात् कारणात् परि इति उपसर्गः, स्थितिः इत्यत्र स्था धातुः अस्ति, उपसर्गात् अनन्तरं स्था धातुः अस्ति, अतः सकारस्य षकारः भवेत्। परिष् स्थितिः इति भवेत्। यदि षकारः क्रियते तदनन्तरं ष्टोः ष्टुना ष्टुः इति सूत्रेण तत्र पुनः ठकारः आगच्छेत्, परिष्ठितिः इति रूपं सिद्धं भवेत् इति पूर्वपक्षः आसीत्। किन्तु तस्य अस्माभिः अन्या गतिः कल्पिता। किमर्थमिति चेत् परिस्थितिः इत्यत्र परि इति उपसर्गात् साक्षात् अग्रे ष्ठा धातुः नास्ति, परिगता स्थितिः इति तस्य अर्थविवरणं कृतं। मध्ये गमुधातुः अस्माभिः योजितः, संश्लेषः कृतः अस्ति। तस्मात् कारणात् साक्षात् अग्रे स्था धातुः नास्ति, अतः परिस्थितिः इति वक्तुं शक्यम् इति स्पष्टीकरणं कृतम् आसीत् परिस्थितिशब्दविषये। अत्रापि तादृशमेव
स्थानम् अस्ति। निस्थानम् इत्यत्र पठामः इदानीं। निर् इति उपसर्गपूर्वकात् ष्ठा धातोः अधिकरणे ल्युट् प्रत्ययः। निर् इत्येतस्मात् निमित्तात्, एतद् निमित्तं, निमित्तात् परस्य ष्ठा धातुगतस्य सकारस्य षत्वं करणीयमासीत्। कुतः षत्वं न भवति इति प्रश्नः अत्रापि उद्भवेत् एव। परिस्थितिः इत्यत्र यथा प्रश्नः उद्भूतः आसीत् तथैव अत्रापि प्रश्नः उद्भवेत् एव। किन्तु अत्रापि अस्माभिः उपायः आश्रीयते। निस्थानम् इत्यस्य विग्रहः उच्यते निर्गत्य तिष्ठन्ति अत्र कानि यानानि, निर्गत्य तिष्ठन्ति अत्र यानानि इति निस्थानम्। एवं यदि उच्यते उपसर्गस्य अनन्तरं गम धातुः भवति। निर्गत्य इति उच्यते खलु, तस्मात् कारणात् निर् इति उपसर्गस्य अनन्तरं गम धातुः उक्तः अस्ति, साक्षात् ष्ठा धातुः नास्ति। अतः उपसर्गस्य गम धातोश्च योगः न तो ष्ठा धातोः योगः। तस्मात् कारणात् उपसर्गयोग अभावात् उपसर्गात् सुनोति स्यति इत्यादि सूत्रेण षत्वं न भवति। तस्मात् कारणात् निस्थानम् इति रूपं शुद्धमेव इति। एवं गम धातोः प्रश्लेषात् षत्वं निवार्यते। निर्गत्य तिष्ठन्ति यानानि अत्र इति कथनावसरे निर् उपसर्गस्य अनन्तरं गम धातोः प्रश्लेषः क्रियते। तस्मात् कारणात् उपसर्गस्य ष्ठा धातोश्च साक्षात् योगः नास्ति, षत्वं निवारितं भवति। भाष्योक्तः एव अयं क्रमः इत्यतः एतस्य अनुसरणं न दोषाय। स्थितस्य गतेः चिन्तनाय अयं क्रमः आश्रीयते इति लेखकः पुनः लिखति। परिस्थिति शब्दः दृश्यतां पुनः इति सूचितवान् अस्ति। अस्माभिः बहु चिन्तनं करणीयं नास्ति। रैल्वे स्टेशन् इत्यर्थे रेल निस्थानम् इति उच्यते चेत् न दोषाय। संशयस्य अवसरः एव नावश्यकः इति यदि चिन्त्यते तर्हि स्थानकम् इति प्रयोगः क्रियताम्। लोकयानस्थानकम्, रेलयानस्थानकम् इत्येव प्रयोगं कर्तुं शक्नुमः शङ्कां विना। निस्थानशब्दस्य प्रयोगः क्रियते, कथं षत्वं नागतम् इति कश्चन यदि पृच्छति अनेन प्रकारेण समाधानं वक्तव्यं भवति। निस्थानशब्दस्य प्रयोगमेव कुर्मः चेत् निस्थानम् इत्यत्र सकारद्वयं लेखनीयं। निस्थानम् अथवा विसर्गसकारौ वा लेखनीयौ। प्रथमं नि अनन्तरं विसर्गः अनन्तरं स्थानं। तो एकः विसर्गः एकः सकारः अथवा सकारद्वयम् एवं वा लेखनं करणीयं। केवलम् एकस्यैव सकारस्य लेखनं न कर्तव्यम्। एषा जागरूकता अस्माभिः वोढव्या, न विस्मर्तव्यम्। एवं निस्थानशब्दविषये चिन्तनं कृतमस्ति। अनन्तरमस्ति दुर्वासः कोपशीलः मुनिः। वस्तुतः एतस्य शब्दस्य विषये आरम्भे एव चिन्तनम् एकवारं प्रवृत्तमस्ति, पुनः स्मारणमपि भवति, पठामः। दुर्वासः कोपशीलः मुनिः। दुर्वासः इति
अपशब्दः। दुर्वासाः इति प्रयोक्तव्यम्। दुर्वासः शब्दः सकारान्तः, दुर्वासस् इति प्रातिपदिकम्। दुर्वासस् शब्दः सकारान्तः, दुर्वासस् इति प्रातिपदिकम्। तस्मात् प्रथमा विभक्तेः एकवचने कृते दुर्वासाः इति रूपम्। विसर्गात् पूर्वम् आकारः एव श्रूयते, न तु अकारः। सः अकारान्तः इति केषाञ्चित् भ्रमः। कश्यपः इव, तथैव अन्यः कश्चन भरद्वाजः इव दुर्वासा इति अकारान्त शब्दः इति केषाञ्चित् भ्रमः भवितुम् अर्हति। तथा भ्रान्तैः न भवितव्यम्। दुर्वासस् शब्दः प्रथमा विभक्तौ एकवचने दुर्वासाः इति रूपम् इति स्मर्तव्यम्। अनन्तरम् एवं तर्हि दुर्वासाः इति कथने अस्माकं क्लेशः अस्ति। अतः वयम् उपायं कुर्मः। दुर्वाससा सह मुनिमपि योजयित्वा दुर्वासमुनिः इति वदामः इति केचन वदेयुः। दुर्वासमुनिः शकुन्तलायै शापं दत्तवान्, एकं वाक्यमस्ति। दुर्वासमुनिः शकुन्तलायै शापं दत्तवान्। किन्तु दुर्वासमुनिः इति अशुद्धम्। किमर्थम् इति चेत् दुर्वासस् इति प्रातिपदिकम्, अनन्तरं मुनिः इत्यस्ति। तयोर्मध्ये समासः यदा क्रियते दुर्वासो मुनिः इति रूपं भवति। दुर्वासो मुनिः इति प्रयोक्तव्यम्। दुर्वासः शब्दः सकारान्तः इति पूर्वम् उक्तमेव। समासे सकारस्य ऋत्वं भवति, हश्परत्वात् उत्वं भवति, अनन्तरं गुणः भवति। तेन च दुर्वासो मुनिः इति रूपं सिद्धं भवति। मकारः हश् वर्णेषु अन्तर्गतः अस्ति, तस्मात् कारणात् हसि च इत्यनेन उत्वम् अनन्तरं गुणः इत्यादिकं भवति। दुर्वासो मुनिः इति रूपं सिद्धं भवति। अतः दुर्वासः इति अकारान्तत्वेन प्रयोगः अपि दोषाय। दुर्वासमुनिः इति मुनिशब्दं योजयित्वा प्रयोगः, तथा प्रयोगः अपि दोषाय। दुर्वासाः मुनिः शापं दत्तवान् इति वक्तुं शक्नुमः। अथवा दुर्वासो मुनिः समासं कृत्वा दुर्वासो मुनिः शापं दत्तवान्, एवमपि प्रयोगः कर्तुं शक्यः। अनन्तरमस्ति मेनका शब्दः। मेनका शब्दविषये चिन्तनं नास्ति। मेनका नाम अप्सरकन्या भूलोकम् आगता। मेनका नाम अप्सरकन्या भूलोकम् आगता। अत्र अप्सरकन्या इति अपशब्दः। किमर्थम् इति चेत् अप्सरः कन्या इति प्रयोगः करणीयः। अप्सरकन्या न अप्सरः कन्या। किमर्थम् इति चेत् अप्सरः शब्दः सकारान्तः, यथा दुर्वासस्य शब्दः सकारान्तः अस्ति, एवमेव अप्सरस्य शब्दः अपि सकारान्तः। अप्सराः, अप्सरसौ, अप्सरसः इति रूपाणि भवन्ति। स च बहुवचनान्तः अप्सरसः
इति यद्यपि उक्तमस्ति किन्तु एकवचनान्तप्रयोगोऽपि शिष्टसम्मतः एव अस्ति इति प्रथमाध्याये उक्तमस्ति। अतः उर्वशी अप्सराः इति वक्तुं शक्नुमः, उर्वशी अप्सरसः इत्यपि वक्तुं शक्नुमः, किन्तु वयम् एकवचनप्रयोगः अस्ति इति मत्वा अङ्गीकृत्य उर्वशी अप्सराः इति उक्तवन्तः। अतः एकवचनान्तप्रयोगः अपि शिष्टसम्मतः एव इति उक्तमस्ति। भवतु नाम इदानीम् अप्सरस् शब्दः यः अस्ति तेन सह कन्या इति शब्दं योजयित्वा अस्माभिः समासः करणीयः अस्ति। अप्सराः कन्या इति विग्रहे अप्सरस् शब्दस्य प्रातिपदिकरूपेण अवस्थितौ अप्सरस् अनन्तरं कन्या एवं यदा स्थितमस्ति तदा कुप्वोः कप्पौ च इति सूत्रेण सकारस्य जिह्वामूलीयत्वं विसर्गः वा। अप्सरस् शब्दः अस्ति, सकारस्य विसर्गः भवति अथवा जिह्वामूलीयं भवति। जिह्वामूलीयं नाम ककारात् पूर्वं विसर्गसदृशं यद्रूपं भवति, यस्य लेखनम् अर्धविसर्गरूपेण क्रियते तद् जिह्वामूलीयम् इति कथ्यते। विसर्गस्य पूर्णम् उच्चारणं न क्रियते तादृशस्य। अप्सरः कन्या इति सकारस्य जिह्वामूलीयत्वं वा वक्तव्यं, विसर्गः वा वक्तव्यः। पूर्णं विसर्गमपि लेखितुं शक्नुमः, अर्धविसर्गरूपं तादृशं जिह्वामूलीयमपि लेखितुं शक्नुमः एव। तस्मात् अप्सरः कन्या इति अप्सरः कन्या इति वा रूपं। पुस्तके द्वितीयं यद् रूपं दर्शितम् अस्ति तत् जिह्वामूलीयसहितं रूपं। जिह्वामूलीयरूपं नाम ककारात् पूर्वं विसर्गः उच्चारणीयः भवति चेत् विसर्गस्य अर्धभागस्य चित्रमिव तथा दर्शितमस्ति, तस्य जिह्वामूलीयम् इति नाम। अतः द्वितीयं रूपमिदस्ति जिह्वामूलीयसहितं रूपं तद्। अप्सरः कन्या द्वयोरपि उच्चारणे नातिभेदः अस्माभिः अवगम्यते। अप्सरः कन्या इत्येव रूपं भवति, न तु अप्सरकन्या इति। एकम् उदाहरणं दर्शितमभूत्। एवमेव अप्सरस् शब्दस्य अन्यैः शब्दैः सह समासः भवति चेदपि तत्रापि अस्माभिः जागरूकता वोढव्या। कथम् इति चेत् अप्सरसां गणः इत्यस्ति चेत् अप्सरस् शब्दस्य गणशब्दस्य च समासः यदा क्रियते अप्सरो गणः इति वक्तव्यं भवति। तथैव अप्सरसां नगरी, अप्सरस् तथैव नगरी अनयोः शब्दयोः समासे कृते अप्सरो नगरी। एवमेव अप्सरसः पुत्री, शकुन्तला अप्सरसः पुत्री। अस्य अनयोः शब्दयोः अप्सरस् शब्दस्य पुत्री शब्दस्य च समासः यदा क्रियते अप्सरः पुत्री इति वक्तव्यम्। एवमेव अप्सरसां कुलम् अप्सरः कुलम्, अप्सरसां कुलम् अप्सरः कुलम् इत्यादयः अपि प्रयोगाः ज्ञातव्याः। विसर्गसन्धि प्रक्रिया अत्र स्मर्तव्या। कुत्रचित् उत्वम् अनन्तरं गुणः भवति, अप्सरो गणः इत्यत्र। कुत्रचित् विसर्गः तथैव तिष्ठति, अप्सरः कन्या इत्यत्र। किमर्थं तथा भवति इति चेत्
विसर्गसन्धिप्रक्रिया अस्माभिः द्रष्टव्या। अग्रिमं वाक्यमस्ति, प्रकोष्ठे अनुकूलं बहु अस्ति। कश्चन अतिथिः आगच्छति, तस्य प्रकोष्ठे वयं व्यवस्थां कल्पयामः, अनन्तरं पृच्छामः प्रकोष्ठे अनुकूलम् अस्ति वा इति पृच्छेम कदाचित्। अनुकूलम् इति पदम् अत्र परिहरणीयम्, आनुकूल्यम् इति प्रयोक्तव्यम्। अनुकूलमस्ति वा इति न, प्रकोष्ठे आनुकूल्यम् अस्ति किम् इति प्रयोगः करणीयः। किमर्थं? 87तमं पृष्ठं, वक्त्रा अत्र भाववाचकः शब्दः प्रयोक्तुम् इष्टः। अनुकूलता अस्ति वा इति सः प्रष्टुम् इष्टवान्। वस्तुतः अनुकूलशब्दः धर्मीपरः, नाम प्रकोष्ठः अनुकूलः इति भवितुमर्हति। अनुकूलशब्दः धर्मीपरः, अनुकूलस्य भावः आनुकूल्यम्, अनुकूलता इत्यपि वक्तुं शक्यते। अतः आनुकूल्यम् इति पदमेव प्रयोक्तव्यम्। अथवा अनुकूलता, तस्य भावः त्वतलौ, अनुकूलत्वम्, अनुकूलता अथवा आनुकूल्यम् इति वा प्रयोक्तुं शक्यते। यदि अनुकूल शब्द प्रयोगे एव प्रीतिः, न अहम् अनुकूल शब्दं त्यक्तुं न इच्छामि, अनुकूल शब्दे मम महती प्रीतिरस्ति इति कश्चित् यदि वदेत्, यदि अनुकूल शब्द प्रयोगे एव प्रीतिः तर्हि प्रकोष्ठः अनुकूलः अस्ति इति प्रयुज्यताम्। अमारम्भे यथा उक्तवान्, प्रकोष्ठः अनुकूलः अस्ति, प्रकोष्ठः एव अनुकूलः अस्ति, तथा प्रयोगः योग्यः भवति। अनुकूल शब्दं प्रकोष्ठस्य विशेषणं क्रियताम्। प्रकोष्ठः कीदृशः अस्ति? अनुकूलः प्रकोष्ठः अस्ति। प्रकोष्ठः इति विशेष्यम्, अनुकूलः इति विशेषणम्। अतः अनुकूलः प्रकोष्ठः, अनुकूला व्यवस्था, एवं प्रयोगः भवितुम् अर्हति। अग्रिमं वाक्यमस्ति, एतद्विषये किञ्चित् अधिकं चिन्तनीयमस्ति। प्रथमं तु अहम् अत्र यदस्ति तदेव यथा अस्ति तथैव पठामि, किञ्चित् विवरणं करोमि। भारतसदृशे विशाले देशे अभिप्रायभेदः सहजः। भारतं विशालः देशः अस्ति, भारतसदृशे देशे विचारभेदस्तु अत्यन्तं सहजः। भारतसदृशे इति प्रयोगः अनुचितः। अत्र भारतशब्दः प्रयोक्तव्यः। भारतं विशालः देशः, अत्र अभिप्रायभेदः सहजः इति वक्तुम् इच्छति वक्ता। भाषणं कुर्वन् अस्ति, सः किं वक्तुम् इच्छति? भारतं विशालः देशः अस्ति, अत्र अभिप्रायभेदः सहजः इति सः वक्तुम् इच्छति। किन्तु तेन पदप्रयोगः कृतः अस्ति भारतसदृशे देशे। भारतसदृशः देशः कश्चित् अन्यः भवति, न तु भारतम्। भारतसदृशः देशः इत्युक्तं किल तेन, भारतं तु अस्ति, भारतसदृशः देशः इत्युक्ते अन्यः देशः भवति। वक्ता तु भारतविषये वक्तुम् इच्छति, न तु भारतसदृशस्य अन्यस्य कस्यचित् देशस्य विषये। अतः विशाले भारतदेशे इति आनुपूर्वी
शोभते। सदृश शब्द प्रयोगात्तु अन्यस्य देशस्य प्रतीतिः भवति न तु भारतस्य। तत्तो वक्त्रा न इष्टम्। अतः अभिप्रायानुगुणस्य शब्द प्रयोगस्य विषये अधिकम् अवधानं दातव्यम्। भारत सदृश देशः इत्युच्यते, तत्र भारतम् अन्तर्गतं न भवति। तस्मात् कारणात् एवं वाक्यप्रयोगः न करणीयः इति ग्रन्थकारस्य आशयः अस्ति। अहमत्र अन्यदपि किञ्चित् विवरीतुम् इच्छामि, किन्तु एतादृशाः बहवः प्रयोगाः काव्येषु दृश्यन्ते। तत्र सदृशशब्दप्रयोगः कृतः चेत् तद् अन्यदेव इति अर्थः भवेदेव इति नास्ति। तादृशान्यपि कानिचित् उदाहरणानि दृश्यन्ते। अहं द्वित्राणि उदाहरणानि प्रदर्शयितुम् इच्छामि। वाल्मीकि विरचिते श्रीमद् रामायणे अयोध्याकाण्डे त्रयोविंशतितमे सर्गे षष्ठे श्लोके एतद् वाक्यमस्ति। कथं ह्येतदसम्भ्रान्तः त्वद्विधो वक्तुमर्हति। रामं प्रति लक्ष्मणस्य वचनम् एतदस्ति। त्वद्विधः नाम त्वत्सदृशः। त्वत्सदृशः एतादृशं वाक्यं कथं वक्तुमर्हति। लक्ष्मणः रामम् उद्दिश्य वदन् अस्ति। रामेण एव इदानीं पित्रा अरण्यगमनाय अहं सूचितः, मया इदानीम् अरण्यं प्रति गन्तव्यम्, दैवमेव परम्, अतः मया वनं प्रति गन्तव्यम् इति रामः वदति। रामस्य वचनं श्रुत्वा तस्य प्रतिस्पन्दरूपेण लक्ष्मणः वदन् अस्ति, त्वद्विधः जनः एतादृशं वचनं कथं वदति। तर्हि त्वद्विधः जनः इत्युक्ते त्वत् भिन्नः एव जनः इति अर्थः न भवति, तत्र त्वम् अपि अन्तर्गतः भवति। एकम् उदाहरणं। द्वितीयम् उदाहरणं तदपि श्रीमद् रामायणस्य एव अयोध्याकाण्डे एव अस्ति। या पुत्रमीदृशं राज्ञः प्रवासयति धार्मिकं वनवासे महाप्राज्ञं सानुक्रोशं जितेन्द्रियम्। अयोध्याकाण्डे 49तमे सर्गे 10मः श्लोकः एषः अस्ति। सुमन्त्रः यदा रामम् अरण्यं प्रति नयन् अस्ति, तदा पौराः जानपदाः पुरतः आगच्छन्ति। ते वदन्ति, या नृशंसा कैकेयी ईदृशं पुत्रं प्रवासयति। ते दूरे वासं यथा करोति तथा करोति, ईदृशं पुत्रं सा कीदृशी स्यात् इति तेषां कथनं। तर्हि ईदृशं पुत्रम् इत्युक्ते एषः न, एतत् सदृशः अन्यः कश्चन पुत्रः तं प्रवासयति इत्यर्थस्तु नास्ति। ईदृशं पुत्रम् इत्यत्र एषोऽपि अन्तर्गतः एव अस्ति। ईदृशं रामं सः प्रयोगः अस्ति। तथैव अग्रे रामः यदा शृङ्गिवेरपुरम् आगच्छति, तदा गुहः तस्य स्वागतं करोति। गुहस्य वचनमस्ति, ईदृशं हि महाबाहो कः प्राप्स्यति अतिथिं प्रियम्। ईदृशं प्रियम् अतिथिं कः प्राप्नोति इत्युक्ते ईदृशः नाम त्वं न, त्वत्सदृशः अन्यः इत्यर्थस्तु न। ईदृशेषु
एषः अपि अन्तर्गतः अस्ति। तादृशः प्रयोगः दृश्यते। तथैव पुनः श्रवणकुमारस्य प्रसङ्गः यः अस्ति, दशरथः शब्दवेधी विद्यया श्रवणकुमारं विद्यते, बाणप्रयोगं करोति। यदा तस्य समीपं गच्छति तदा श्रवणकुमारः वदति, कथमस्मद्विधे शस्त्रं निपतेत्तु तपस्विनी। अस्मद्विधे नाम अस्मत् सदृशे तपस्वी जने कथं शस्त्रं निपतति इति पृच्छन् अस्ति। तर्हि अस्मद्विदः नाम अहं न, अन्यः जनः, तस्मिन् कथं शस्त्रं पतति इति अर्थः वा? नैव। व्रणितः एव श्रवणकुमारः वदन् अस्ति। अस्मद्विधः जनः इति वदति चेत् तत्र अहमपि अन्तर्गतः एव। तत्रैव अग्रिमश्लोके 28तमे श्लोके पुनरपि अस्ति, कथं नु शस्त्रेण वधो मद्विधस्य विधीयते। शस्त्रेण मद्विधस्य वधः कथं विधीयते? वधः कृतः अस्ति, मम वधः न कृतः इत्यर्थः सिद्ध्यति। मद्विधस्य इत्युक्ते अहं न, अन्यः एव इति अर्थः स्वीक्रियते चेत् अहम् इति अर्थः न भवति एव। तस्मात् कारणात् अहं किं वदामि इति चेत्, एतादृशाः बहवः प्रामाणिकाः प्रयोगाः सन्ति इति कारणतः भारतसदृशे विशाले देशे अभिप्रायभेदः सहजः इति प्रयोगः शुद्धः भवितुम् अर्हति। भारतसदृशः विशालः देशः इति यदि वदामः, विशालेषु देशेषु भारतमपि अन्तर्गतं भवति। तस्मात् कारणात् भारतसदृशे देशे इत्यपि प्रयोगः भवितुमर्हति। ग्रन्थकारः सर्वदापि वदति, यदि प्रामाणिकाः प्रयोगाः लभ्यन्ते तर्हि अङ्गीकर्तुं शक्यम् इति। इदानीं केचन प्रामाणिकाः प्रयोगाः पुरतः संस्थापिताः सन्ति, निश्चयेन सः अङ्गीकरिष्यति इति अहं चिन्तयिष्यामि। अग्रे गच्छामः। तत्सदृशमेव अग्रिमं वाक्यं, भवादृशे सति का भीतिः अस्माकं। भवादृशे सति अस्माकं का भीतिः? भवति सति इति प्रयोगः साधुः। धीरं बुद्धिमन्तं वा कञ्चित् उद्दिश्य उक्तं वाक्यम् एतत्। वक्त्रा पुरतः स्थितस्य भवत्पदवाच्यस्य जनस्य एव सत्ता इष्यते, न तु तत्सदृशस्य अन्यस्य कस्यचित्। स च भावः भवादृशे सति इत्येतस्मात् न प्रतीयते। तस्मात् भवति सति इति प्रयोगः एव अपेक्षितस्य भावस्य अभिव्यञ्जने समर्थः। एतद्विषयेपि पूर्वतनः एव आशयः। भवादृशे जने सति का भीतिः अस्माकं। भवान् स्यात्, भवत्सदृशः अन्यः जनः स्यात्, भवादृशः इत्यत्र भवान् अपि अन्तर्गतः एव अस्ति। तस्मात् कारणात् एवं कथनेनापि दोषः न भवेत् इति मदीयं चिन्तनं। प्रामाणिकप्रयोगः प्रदर्शितः अस्ति, तस्मात् कारणात् एवं प्रयोक्तुं शक्येत इति अहं चिन्तयामि। ततः अग्रिमम्, अस्माकं माताश्री सम्यक् बोधयति। गुरुकुलम् अस्ति, तत्र शिक्षिका अस्ति। ताः शिक्षिकाः शिक्षिका शब्देन न उच्यन्ते, गौरवेण बालाः वदन्ति, अस्माकं माताश्री अस्मान् सम्यक् बोधयति। माताश्री इति अपशब्दः, मातृश्रीः इति वक्तव्यं। मातृश्रीः विद्यालयस्य बालकस्य
बालिकायाः वा उक्तिः इयम्। केषुचित् विद्यालयेषु गुरुकुलेषु वा अध्यापिकाः निर्दिश्यन्ते मातृश्री शब्देन, माताश्री शब्देन। तत्र पुनः श्रीः इत्येषः न ण्यन्तः, अतः प्रथमैकवचने कृते न सुलोपः, तस्मात् विसर्गस्य श्रवणम्। अतः श्रीः, माताश्रीः इति श्रीः इति विसर्गसहितमेव वक्तव्यम् इति एकः विषयः। माताश्रीः इति न, श्रीः इति वक्तव्यम् इति एकः विषयः। द्वितीयः विषयः, मातृशब्दः अनन्तरं श्रीः इति शब्दः। मातृश्रीः इति स्थिते मातृरूपा श्रीः इति मध्यमपदलोपी समासः वक्तव्यः भवेत्। मातृश्रीः इति उच्यते। तस्य विग्रहवाक्यं कथम् इति कश्चन पृच्छति चेत्, मातृस्वरूपा श्रीः मातृश्रीः इति वक्तव्यं भवेत्। स्थितस्य गतिः खलु चिन्तनीया। एतस्य शब्दस्य प्रयोगः करणीयः, प्रयोगः समर्थनीयः, तदर्थं गतिः चिन्त्यमाना अस्ति। मातृशब्दस्य प्रातिपदिकरूपेण स्थितौ मातृशब्दः श्रीशब्दः, समासे कृते सते मातृश्रीः इति रूपम्। प्रातिपदिकं तु मातृ इति। आकारः प्रथमैकवचनान्ते श्रूयते, न तु प्रातिपदिके। मातृशब्दः एव प्रथमपुरुषे प्रथमाविभक्तौ एकवचने माता इति तत्र श्रवणसमये आकारः श्रूयते। एवमेव पितृश्रीः भ्रातृश्रीः इत्यादयः अपि। इदं तु स्मर्तव्यं यत् न एषा संस्कृतशैली। कारणं किमस्ति? प्रादेशिकभाषायाम् एवं प्रयोगः श्रूयते। वयं महाभारतं धारावाहिनीं पश्यन्तः स्मः। तत्र यः पुत्रः मातुः विषये वदते माताश्री इति वदति, पितुः विषये यदा वदति पिताश्री इति वदति। तद् श्रुत्वा प्रायः वयं तथा दोषं कुर्वन्तः स्याम। किन्तु एषा संस्कृतस्य शैली न, दोषः अपि भवति। तस्मात् मातुः विषये मातृश्रीः इति प्रयोगः करणीयः। पितुः विषयेपि यदि आवश्यकं पितृश्रीः भ्रातृश्रीः इति प्रयोगः क्रियताम्। पिताश्री भ्राताश्री माताश्री इति प्रयोगः न करणीयः। स्पष्टा धारणा एतद्विषये। अग्रिमं वाक्यमस्ति, अहं तं पृष्टवान्, तेन कापि प्रतिक्रिया न दर्शिता। अहम् एवं करोमि वा गच्छामि वा इति अहं किञ्चित् पृष्टवान्, किन्तु तेन कापि प्रतिक्रिया न दर्शिता। प्रतिक्रिया इति अस्थाने प्रतिस्पन्दशब्दः शब्दान्तरं वा प्रयोक्तव्यं। प्रतिस्पन्दः। प्रतिक्रिया शब्दः प्रतीकारार्थकः अस्ति, निवारणोपायार्थकः वा अस्ति। निवारणम् इत्यर्थेपि तस्य प्रयोगः क्रियते। मस्ते चिन्तनीया हि विपदाम् आदावेव प्रतिक्रिया। तत्र निवारणोपायः इत्यर्थः। प्रतिक्रिया शब्दः अन्यस्मिन् अर्थे अस्ति। क्रियायाः अनन्तरं या
अन्यस्य क्रिया भवति सा प्रतिक्रिया शब्दः सा सा प्रतिक्रिया भवति तां प्रतिक्रिया शब्दः बोधयितुं नार्हति। प्राचीनैः कुत्रापि तस्मिन् अर्थे प्रयोगः कृतः न दृश्यते। अतः प्रतिस्पन्दः इत्यस्य प्रयोगः वरं शब्दान्तरं वा प्रयोक्तव्यम्। अग्रिमं वाक्यमस्ति भवान् अस्वस्थः सन्दर्भेऽस्मिन् जागरूकता आवश्यकी। अस्मिन् सन्दर्भे जागरूकता आवश्यकी। एवं न वक्तव्यम्। अवसरेऽस्मिन् सन्दर्भेऽस्मिन् न अवसरेऽस्मिन् इति प्रयोक्तव्यम्। सन्दर्भशब्दः अत्र अस्थाने प्रयुक्तः अस्ति। सन्दर्भशब्दः अस्ति संस्कृते। सन्दर्भः नाम ग्रन्थः। सन्दर्भशब्दस्य वस्तुतः अर्थः ग्रन्थः इति। योजनम् इत्यादयः अर्थाः तस्य सन्ति। तस्य शब्दस्य योजनम् इत्यर्थोऽपि अस्ति। कोशः यथा सन्दर्भस्तु प्रबन्धः स्यात् इति कोशः। श्रन्थनं ग्रन्थनं गुम्फः सन्दर्भो रचना नना इति वैजयन्ती कोशः। अवसरादयः अर्थाः तस्य पदस्य न उक्ताः। तस्मात् अवसरः इति प्रयोगः वरम्। शब्दान्तरस्य प्रयोगः अपि भवितुम् अर्हति। केनचित् कश्चन ग्रन्थः रचितः अस्ति चेत् एषः तेन सन्दृब्धः इति प्रयोगः क्रियते। सन्दृब्धः ग्रन्थः। सन्दर्भशब्दः वस्तुतः तस्मिन् अर्थे प्रयोक्तव्यः। अतः एतादृशेषु प्रसंगेषु अवसरेऽस्मिन् इति प्रयोगः वरम्। अन्तिमम् 88तमे पृष्ठे अन्तिमं वाक्यम्। अत्रत्या प्रकृतिः रमणीया अस्ति। कश्चन जनः आगतवान्, अस्माकं नगरं दृष्टवान्, सर्वत्र बहु सुन्दरमस्ति। सः वदति अत्रत्या प्रकृतिः रमणीया अस्ति। प्रकृतिः इति पदम् अस्थाने। तर्हि किं प्रयोक्तव्यं? निसर्गशब्दस्य प्रयोगः वरम्। अत्रत्यः निसर्गः सुन्दरः अस्ति। एवं प्रयोगः वरम्। प्रकृतिः इति पदस्य बहवः अर्थाः सन्ति। स्वभावः, सृष्टिकारणीभूता, प्रजाः इत्यादयः अर्थाः सन्ति एव। कश्चन जनः अस्ति, सदा कुप्यति, वदामः तस्य प्रकृतिः एव तादृशी। नाम अत्र कस्मिन् अर्थे? तस्य स्वभावः इत्यर्थे प्रयोगः कृतः अस्ति। तथैव सांख्याः वदन्ति प्रकृतेः पुरुषस्य च मेलनेन सर्वं सिद्ध्यति इति वदन्ति। तत्र प्रकृतिशब्दस्य अर्थः अस्ति सृष्टिकारणीभूता इत्यर्थः। तथैव अयोध्यायाः प्रकृतयः सर्वाः रामस्य अभिषेकम् अङ्गीकृतवत्यः। अत्र प्रकृतिशब्दस्य अर्थः अस्ति प्रजाः इत्यस्ति। एवं विविधेषु अर्थेषु प्रकृतिशब्दस्य प्रयोगः क्रियते। अत्र तु अत्रत्या प्रकृतिः रमणीया वर्तते इति वाक्ये वक्त्रा तु दृश्यमाना सृष्टिः वर्ण्यते। प्रकृतिपदं सृष्टिं न बोधयति।
अपि तु सृष्टिकारणीभूतं तत्त्वं बोधयति। तथा हि प्रयोगः विश्वोत्पत्तिनिमित्तत्वात् प्रकृतिः प्रोच्यते बुधैः। वेदान्तकौस्तुभग्रन्थस्य किञ्चन वचनम् इति। प्रकृतिः भवति कारणं, वक्त्रा तु कार्यं वक्तुम् इष्यते। अत्रत्या प्रकृतिः अत्यन्तं रमणीया अस्ति। यद् सृष्टं कार्यं यदस्ति तद् वक्तुम् इष्यते तेन। तस्मात् निसर्गः सृष्टिः इत्यादिषु अन्यः शब्दः प्रयोक्तव्यः। सरलः मार्गः इत्युक्ते अत्रत्यः निसर्गः रमणीयः अस्ति, एवं प्रयोगकरणमेव सुखावहं भवितुमर्हति। अद्यतनकक्ष्यां समापयामि। नमो नमः।